गुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवम् यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुग्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। परं ब्रह्मैवाज्ञं ब्रह्मपरिगतम् अशेषचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। अत्र श्रीमद्वेदार्थसंग्रहे निवर्तकज्ञानोत्पत्ति सामग्रीः न उपलभ्यते इति च इदानीम् उपपादयति। प्रपञ्चस्य निवृत्तिः भवेत्, भेदस्य निवृत्तिः भवेत्। भेदस्य निवृत्तिः ऐक्यज्ञानात् अभेदज्ञानात् आत्मैकत्वविज्ञानात् प्रपञ्चनिवृत्तिः भवति इत्युपपादयति। आत्मैकत्वविज्ञानं प्रपञ्चभेदनिवर्तकज्ञानं। प्रपञ्चभेदनिवर्तकज्ञानं यद्वर्तते आत्मैकत्वविज्ञानं तत्कृते तादृश आत्मैकत्वविज्ञानस्य कृते या सामग्री सा न उपपद्यते। सामग्री अनुपपत्या आत्मैकत्वज्ञानं न जायते। आत्मैकत्वज्ञानं न जायते, अतः प्रपञ्च निवृत्तिः न भवति। अतः स्पष्टयन्ति, निवर्तकज्ञानस्य कृते या सामग्री, आत्मैकत्वविज्ञानस्य कृते या सामग्री, तत्सामग्री अनुपपत्तिवर्णनम् इदानीम् अत्र अस्मिन् प्रकरणे करोति। किञ्च इत्यादिना। किञ्च निवर्तकज्ञानस्य ज्ञातुः सामग्रीभूतशास्त्रस्य च ब्रह्मव्यतिरिक्ततया यदि बाध्यत्वमुच्यते हन्त तर्हि प्रपञ्चनिवृत्तेः मिथ्यात्वमापततीति प्रपञ्चस्य सत्यता स्यात्। स्वप्नदृष्टपुरुषवाक्यावगतपुत्रादिमरणस्य मिथ्यात्वेन पुत्रादिसत्यतावत् किञ्च तत्त्वमस्यादिवाक्यं न प्रपञ्चस्य बाधकं भ्रान्तिमूलत्वात् भ्रान्तप्रयुक्तरज्जुसर्पबाधकवाक्यवत्। निवर्तकज्ञानस्य ज्ञातुः, निवर्तकज्ञानम् आत्मैकत्वविज्ञानं, तत् ज्ञातरि जायते। तादृश निवर्तकज्ञानमस्ति खलु आत्मैकत्वविज्ञानं, तत्कृते सामग्री का इति चेत् शास्त्रं वेदादिकं। वेदेपि विशेषतः यत् तत्त्वमस्यादिवाक्यं वर्तते तत् अत एव वदन्ति तत्त्वमस्यादिवाक्यजन्यज्ञानात् आत्मैकत्वविज्ञानं जायते। तस्मात् आत्मैकत्वविज्ञानात् प्रपञ्चभेदनिवृत्तिः भवति इति खलु उपपादयन्ति।
ते उपपादयन्ति। अतः आत्मैकत्वविज्ञानस्य कृते निवर्तकं ज्ञानमस्ति खलु, शास्त्रज्ञानं सामग्री आत्मैकत्वज्ञानं निवर्तकज्ञानं भेदनिवर्तकज्ञानं तत्कृते सामग्री शास्त्रं। शास्त्रं तु ब्रह्मापेक्षया व्यतिरिक्तमेव, सत्यं यत् परं ब्रह्म वर्तते, तस्मात् यत् भिन्नं प्रपञ्चः अस्ति तदन्तर्गतमेव इदं शास्त्रमपि वेदादिकमपि। वेदगतम् इदं तत्त्वमस्यादिवाक्यमपि वेदः एव खलु, शास्त्रमेव खलु। प्रपञ्चः भ्रान्तिमूलः खलु, प्रपञ्चान्तर्गतं शास्त्रमपि भ्रान्तिमूलं। भ्रान्तिमूलः कश्चित् पुरुषः, स्पष्टरूपेण अयं भ्रान्तिमूलः इति अहं जानामि, भ्रान्तः अयमिति जानामि, तर्हि सः वदति नायं सर्पः रज्जुः इति, तत्र प्रमाणज्ञानं भवति वा? न भवति। अत्र या भ्रान्तिः उत्पन्ना रज्जुसर्पणी, रज्जौ सर्पभ्रान्तिः, सा भ्रान्तिः प्रामाणिकज्ञानात् निवर्तते। इदं तु प्रामाणिकज्ञानमेव न, भ्रान्तिमूलं ज्ञानं, यतोहि अयं भ्रान्तः, प्रपञ्चः भ्रान्तिमूलः, भवन्तः एव वदन्ति। यथा भ्रान्तिमूलवचनेन भ्रान्तेः निवृत्तिर्न भवति, रज्जुसर्पभ्रमनिवृत्तिः न भवति, तथा भ्रान्तिमूलवचनमिदं वेदं शास्त्रं। कुतः? प्रपञ्चः एव भ्रान्तिमूलः, प्रपञ्चान्तर्गतः वेदोऽपि भ्रान्तिमूलः। भ्रान्तिमूलात् वेदवाक्यात् आत्मैकत्वज्ञानं कथं जायते? अतः सा सामग्री एव भवितुं नार्हति शास्त्रम्। अतः सामग्र्यनुपपत्तिः कस्य कृते? यदात्मैकत्वविज्ञानं भवति तत्कृते या सामग्री शास्त्रं, तत्शास्त्रमेव नोपपद्यते, तदेव भ्रान्तिमूलं। प्रपञ्चान्तर्गतत्वात् शास्त्रस्य। अतः स्पष्टयन्ति आचार्याः, ज्ञातुः तत्सामग्रीभूतस्य, नाम निवर्तकज्ञानं यद्वर्तते आत्मैकत्वविज्ञानं, तत्कृते सामग्रीभूतं किमिति चेत् शास्त्रं। शास्त्रं तु ब्रह्मव्यतिरिक्तं, ब्रह्मव्यतिरिक्तस्य तस्य शास्त्रस्य बाध्यत्वमेव, प्रपञ्चः बाध्यते। हन्त यदि प्रपञ्चः बाध्यः, प्रपञ्चान्तर्गतः वेदः अपि बाध्यः, तर्हि प्रपञ्चनिवृत्तेः प्रपञ्चः निवर्तते, शास्त्रमपि निवर्तते। प्रपञ्चनिवृत्तेः मिथ्यात्वम् आपततीति, प्रपञ्चो निवर्तते, अतः प्रपञ्चः मिथ्या भवति, प्रपञ्चान्तर्गतः वेदः अपि मिथ्या। यदि तत्सत्यं तर्हि प्रपञ्चान्तर्गतं शास्त्रं सत्यम् इति कृत्वा प्रपञ्चस्य मिथ्यात्वम् अपगतं, सत्यत्वमेव आगतम्। अन्यथा इदं पश्यतु, स्वप्नदृष्टपुरुषवाक्यम् एतत्। स्वप्ने किमपि भ्रान्त्या दर्शनमभूत्, तत्पुरुषवाक्यं तत्पुरुषवाक्यापगतपुत्रादिवर्णस्य मिथ्यात्वेन। स्वप्ने कश्चित् आगत्य यद् वक्ति पुत्रमरणस्य वार्तां, तदानीं पूर्णरूपेण सः भयभीतो भवति, भीतो भवति, त्रस्तो भवति, दुःखितो भवति, परन्तु स्वप्नात् उत्थानानन्तरं तद्भ्रान्तिमूलं वाक्यमिति कृत्वा सः तस्मात् सुखेन भवति, तन्निवृत्तो भवति। इदं वाक्यमपि भ्रान्तिमूलं। यथा स्वप्ने दृष्टं वाक्यं भ्रान्तिमूलं, तथा इदानीं वेदवाक्यं भ्रान्तिमूलम् इत्येव भवति, यतोहि प्रपञ्चमूलं तत्, प्रपञ्चान्तर्गतं, मिथ्यान्तर्गतं।
ब्रह्मव्यतिरिक्तस्य मिथ्यात्वात् ब्रह्मव्यतिरिक्तान्तर्गतम् इत्यर्थः। किञ्च तावदेव न तत्त्वमस्यादिवाक्यं न प्रपञ्चस्य बाधकमपि भवति। तत्त्वमसि अयमात्मा ब्रह्मा इत्यादि वाक्यं प्रपञ्चस्य बाधकमपि न भवति, यतोहि स एव बाध्यः। तद्वाक्यमेव बाध्यं खलु, मिथ्याभूतं खलु, भ्रान्तिमूलं खलु। भ्रान्तिमूलेन वाक्येन भ्रान्तेः निवृत्तिः कथं भवति? ऐक्यज्ञानं कथं जायते? न भवति। यथा अप्रामाणिकस्य तस्य वचने भ्रान्तिः न निवर्तते तथा। कुतः न प्रपञ्चस्य न बाधकं, कुतः भ्रान्तिमूलत्वात् भ्रान्तप्रयुक्तरज्जुसर्पबाधकवाक्य वर्तते उक्तं। भ्रान्तः कश्चित् रज्जुसर्पं रज्जुरयं न सर्पः इति वक्ति चेत् तद्वाक्यात् भ्रान्तेः निवृत्तिर्भवति वा न भवति? भ्रान्तः इति ज्ञातत्वात्। एवं प्रपञ्चः बाध्यः इति ज्ञातत्वात् प्रपञ्चान्तर्गतः वेदः अपि बाध्यः शास्त्रमपि बाध्यम् इत्येवं रूपेण ज्ञातत्वात् मिथ्या इत्येवं रूपेण ज्ञातत्वात् भ्रान्तिमूलम् इत्येवं रूपेण ज्ञातत्वात् तस्मात् ऐक्यज्ञानमेव न जायते। निवर्तकं ज्ञानं यद्वर्तते तत्त्वमस्यादिवाक्यात् जायमानम् आत्मैकत्वविज्ञानं तन्न जायते। तन्न जायते चेत् भेदः न निवर्तते, प्रपञ्चभेदः न निवर्तते, प्रपञ्चमिथ्यात्वं स्फुटन्न भवति। अतः यद् निवर्तकज्ञानस्य कृते सामग्रीरूपेण यत् मूलं वर्तते शास्त्रं यत् तस्यापि बाध्यत्वात् तस्मात् अस्य ऐक्यज्ञानस्य प्राप्तिः इत्येव न भवति। अतः तच्छास्त्रमेव सिद्धं न भवति, शास्त्रमेव बाध्यम्। अतः तज्ज्ञान तस्यैव सामग्र्याः एव अनुपपत्तिः, वेदस्यैव अनुपपत्तिः, शास्त्रस्यैव अनुपपत्तिः। अतः सामग्री अनुपपत्त्या ऐक्यज्ञानं न जायते। अन्ततो गत्वा प्रपञ्च निवृत्तिः न भवति इत्यभिप्रायः। ननु च इति पुनः स्वप्ने कस्मिंश्चित् भये वर्तमाने स्वप्नदशायामेव अयं स्वप्नः इति ज्ञाते सति पूर्वभयनिवृत्तिः दृष्टा तद्वदत्रापि स्वप्ने एव स्वप्नभयस्य निवृत्तिरपि भवति खलु। एवम् अयं प्रपञ्चे स्वप्नः, स्वप्ने एव स्वप्नभयनिवृत्तिः इति किमर्थं न स्यात् इत्यपि भवता प्रष्टुं शक्यते। नाम कोऽर्थः? स्वप्नः, स्वप्ने भीतिर्भवति, तदेव पुत्रो मृतः इति अत्यन्तं त्रस्तः भवति, दुःखितः भवति। स्वप्ने एव न भवतां पुत्रः न मृतः, एषः जीवति, यतोहि भवत्या दृष्टः स्वप्नः सः इति वदति। अथवा स्वयं स्वप्ने एव स्वप्नात् जागृतो भवति, स्वप्ने एव स्वप्नात् जागृतो भवति, तदानीं भयनिवृत्तिः भवति। एवम् अत्रापि स्वप्ने एव स्वप्नात् जागृतः, अतः भयनिवृत्तिः भवति। यथा तथा स्वप्नरूपमेव इदं, मिथ्यारूपमेव इदं, भ्रान्तिमूलमेव इदं। भ्रान्तिमूलात् शास्त्रात् भ्रान्तिमूलस्य एतस्य निवर्तकज्ञानस्य ऐक्यज्ञानस्य उत्पत्तिः, तेन प्रपञ्चभेदनिवृत्तिः भवति इति किमर्थं न स्यात् इत्यपि भवता प्रष्टुं शक्यते। यद् नैवं स्वप्नमेलायामेव सोऽपि स्वप्नः इति ज्ञाते सति पुनर्भय अनिवृत्तेरेव दृष्टेति न कश्चित् विशेषः। सोऽपि स्वप्नः इति ज्ञाते सति पुनर्भय अनिवृत्तिः एव दृष्टा। स्वप्ने एव अयं स्वप्नः इत्येवं रूपेण ज्ञातः, परन्तु तथापि तस्य भयनिवृत्तिस्तु न भवति। यावत्पर्यन्तं
जाग्रदवस्थां नायाति न प्राप्नोति तावत्पर्यन्तं भयनिवृत्तिः न भवत्येव। स एव लोके दृष्टः। यामेव सोऽपि स्वप्नः इति ज्ञाते सति पुनर्भय अनिवृत्तेः एव पुनर्भय अनिवृत्तिरेव दृष्टा। स्वप्नवेलायां सोऽपि स्वप्नः इति जायते चेत् भयनिवृत्तिः भवति इत्येवं रूपेण भवन्तः वदन्ति। भयनिवृत्तिर्न भवति, यतोहि सः स्वप्नः निवृत्तमिव ज्ञायते, परन्तु पुनर्भय अनिवृत्तिरेव दृष्टा। कियत्पर्यन्तम् इति चेत् स्वप्नाद् उत्थानपर्यन्तं, जागृतावस्थापर्यन्तम् इत्यर्थः। अतः न दृष्टान् इति न कश्चिद् विशेषः। श्रवणवेलायामेव सोऽपि स्वप्नः इति ज्ञातमेवेत्युक्तम्। अतः इदानीं श्रवणवेलायामेव अनन्तरमेव सोऽपि स्वप्नः इत्येवं रूपेण सोऽपि स्वप्नः इति अनन्तरमेव ज्ञायते। तदानीं तु भयनिवृत्तिरभूरित्येवं रूपेण भवन्तः चिन्तयन्ति। सा भयनिवृत्तिः न भवति। भयन्तु तत्र अनुवर्तते एव, स्वप्नत्वादेव अनुवर्तते। जागृत् नाभूत्, अतः स्वप्नत्वादेव अनुवर्तते। एवमेव दृष्टत्वात् एषा प्रपञ्चनिवृत्तिः एषा प्रपञ्चनिवृत्तिः एतस्मात् शास्त्रात् भवति इत्येवं रूपेण यत् उपपादयन्ति तत् न कथमपि भवितुमर्हति। शास्त्रस्यापि एतस्य मिथ्यात्वान्तर्गतत्वात् मिथ्याभूतप्रपञ्चान्तर्गतत्वात् इत्यभिप्रायः। यदपि चेदमुक्तं भ्रान्तिपरिकल्पितत्वेन मिथ्यारूपमपि शास्त्रं सत् अद्वितीयं ब्रह्म इति बोधयति, तस्य सतः ब्रह्मणो विषयस्य पश्चात्तरबाधादर्शनात् ब्रह्म सुस्थितमेव इति तदयुक्तम्। भ्रान्तिपरिकल्पितत्वेन मिथ्यारूपमपि शास्त्रं, शास्त्रं तु भ्रान्तिपरिकल्पितं, तर्हि प्रपञ्च अन्तर्भूतम्, अतः शास्त्रमपि मिथ्या, शास्त्रजन्यज्ञानमपि मिथ्या। शास्त्रं किं, शास्त्रजन्यज्ञानमपि मिथ्या इत्येव वयं वदामः। अतः मिथ्यारूपादेव शास्त्रात् एतत् ऐक्यज्ञानं भवति। अद्वितीयं ब्रह्म, इदं ब्रह्म इदमेव सत्, एतद् अद्वितीयम्, एतद्विना अन्यत् किमपि नास्ति। ऐक्यज्ञानं तु मिथ्याभूतात् शास्त्रादेव भवति। तस्य सतः ब्रह्मणः विषयस्य पश्चात्तनबाध अदर्शनात् ब्रह्म सुस्थितमेव। यदा ऐक्यज्ञानम् आगतम्, ऐक्यज्ञान आगमन अनन्तरं एतन्निवृत्तं वा इदं गतं वा किं वा किमपि न ज्ञायते, बाधोऽपि न दृश्यते तत्कृते। इदं प्रपञ्चम् इदं जगत् बाधितम् इत्यपि न ज्ञायते खलु। अतः स्पष्टयन्ति पश्चात्तनबाध अदर्शनात् ब्रह्म तु सुस्थितमेव। ब्रह्म ऐक्यम् एकं ब्रह्म इत्येवं रूपेण विद्यमानं यद्वर्तते तत्कृते तु किमपि क्लेशादिकमपि नास्ति। तस्य अद्वितीयत्वम् असद्वितीयत्वं भवति इति तु वक्तुं न शक्यते। अतः तस्य सतः ब्रह्मणः विषयस्य सद्वस्तु खलु तत्, सत् एकमेव तत्, अन्यत् सर्वं तु असत्। यत् पश्चात्तनबाध अदर्शनात् ऐक्यम् अभूत्, एकम् इत्यभूत्, अनन्तरं तु बाधो न दृश्यते। एकज्ञानम् आगतम्, ऐक्यज्ञानम् आगतम्। अहमेव ब्रह्म, अहम् इत्येवं रूपेणापि अन्यस्मात् भिन्नरूपेण तत् नावगच्छति। ब्रह्मज्ञानम् अभूत्, प्रपञ्चो बाधितः, अनन्तरं तु बाधः न दृश्यते। अतः ब्रह्म सुस्थितमेव, ऐक्यज्ञानं तु आगच्छत्येव। परन्तु ऐक्यज्ञानं कस्मात् आयाति? शास्त्रजन्यज्ञानादेव आगच्छति। मिथ्याभूतादेव शास्त्रजन्यज्ञानात् आयाति। तेन कः क्लेशः?
प्रपञ्चबाधस्य तु ऐक्यज्ञानम् आगतं चेत् अनन्तरं तु बाधो न भवति खलु इति चेत् तदपि अयुक्तं कुतः शून्यमेव तत्त्वम् इति वाक्येन तस्यापि बाधितत्वात् यदि एवमुच्यते नाम बाध्यादपि शास्त्रात् मिथ्याभूतादपि शास्त्रात् ऐक्यज्ञानम् आगच्छति शास्त्रमपि मिथ्या शास्त्रजन्यज्ञानमपि मिथ्या तस्मात् मिथ्याभूतादेव शास्त्रात् ऐक्यज्ञानम् आगच्छति इति चेत् सर्वं मिथ्याभूतं खलु तन्मध्ये इदं शून्यम् इति वचनमपि मिथ्याभूतं तर्हि शून्यज्ञानमपि आगच्छति कुतः कस्मात् मिथ्याभूतादेव आगन्तव्यम् इति चेत् मिथ्याभूतात् शास्त्रात् ऐक्यज्ञानम् आगच्छति चेत् मिथ्याभूतात् शास्त्रात् शून्यज्ञानमपि आगच्छति तर्हि शून्यम् इत्येवं रूपेण स्थिरमभूत् अनन्तरम् एतस्य कृते प्रपञ्चबाधः किमपि न दृश्यते इत्यपि स्यात् अतः मिथ्याभूतात् शास्त्रात् ऐक्यज्ञानं भवति अनन्तरं तु प्रपञ्चेन सह कोऽपि सम्बन्धो नास्ति बाधः न दृश्यते बाधोऽपि न दृश्यते खलु इति कः क्लेशः इति वक्तुं न शक्यते वदन्ति इदं शून्यं तत्त्वम् इति वाक्येनापि तस्य बाधितत्वात् इदं भ्रान्तिमूलमेव वाक्यमिति चेत् एतत् शून्यमिति ज्ञानं भ्रान्तिमूलं वाक्यमिति चेत् तदपि भ्रान्तिमूलमेव ऐक्यज्ञानं वाक्यमपि सत् अद्वितीयमिति वाक्यमपि भ्रान्तिमूलम् इति त्वयैवोक्तं तदपि भ्रान्तिमूलमेव तर्हि भ्रान्तिमूलादेव वाक्यात् ऐक्यज्ञानं भवति इति उच्यते चेत् भ्रान्तिमूलात् इयं सर्वं शून्यम् इत्याकारकात् वाक्यादपि शून्यज्ञानम् आगच्छति शून्यज्ञानम् आगच्छति चेत् इदं ब्रह्म सत् इत्याकारकं ज्ञानमपि अपगच्छति अतः तत्तु वाक्यं भ्रान्तिमूलमिति चेत् इदमपि वाक्यं भ्रान्तिमूलम् इति त्वयैव उक्तं पश्चात्तन बाधादर्शनं पश्चात् तु ऐक्यज्ञान आगमनानन्तरं तु बाधः न दृश्यते इत्युक्तं खलु बाधादर्शनं तु सर्वशून्यवाक्यस्यापि सर्वं शून्यम् इति वाक्यमागतं चेत् अनन्तरं किमपि अस्ति इति ज्ञानं नागच्छति पश्चात्तनबाधः न दृश्यते पश्चात्तनसत्त्वं न दृश्यते शून्येन इति विषय पश्चात्तनबाधादर्शनं तु सर्वशून्यवाक्यस्यैव इति विशेषः सर्वशून्यवाक्यम् आगच्छति चेदेव पश्चात्तनबाधः न दृश्यते पश्चात्तनबाधः न दृश्यते चेत् ब्रह्मज्ञानमपि नास्ति अतः सर्वशून्यम् इति चेत् सर्वथा बाधदर्शनमित्याकारकं तु एतस्मादेव भवति इति विशेषः सर्वशून्यवादिनः ब्रह्मव्यतिरिक्तवस्तुमिथ्यात्ववादिनश्च एकं सर्वशून्यवादी इति एकः ब्रह्मव्यतिरिक्तवस्तुशून्यवादी इति अपरः इति अनयोर्मध्ये एक एव विशेषः त्वं ब्रह्म एकं सत्यमित्यङ्गीकरोति सः किमपि नास्ति इति वदति इत्येव खलु स्वपक्षसाधनप्रमाण पारमार्थ्य अनभ्युपगमेन तत्समानः एव भवानपि यतोहि सर्वशून्यवादस्य साधनार्थं साधनार्थं स्वकीयः पक्षः कश्चन भवेत् तस्य सत्यत्वं भवति चेदेव खलु तेन भवान् तत् साधयितुं शक्नोति सर्वशून्यवादी समीपेपि किमपि नास्ति ब्रह्मैकं सत्यं तत् अन्यत् सर्वं मिथ्या इत्येवं रूपेण उच्यमानस् भवत्पक्षेपि किमपि तत्र साधनं नास्ति सः वेदः साधनमिति वक्ति सः एषोपि वेदः साधनमिति वक्ति एषः किमपि साधनं नास्ति इति वदति सर्वं शून्यं तत्कृते सर्वं मिथ्या एतावदेव खलु विशेषः अतः स्वपक्षसाधनप्रमाण पारमार्थ्य अनभ्युपगमेन स्वपक्षस्य साधनार्थं यत् प्रमाणं वर्तते तत् परमार्थतः सत्यम् इति नाङ्गीक्रियते
सर्वशून्यवादी समीपेपि किमपि प्रमाणं प्रामाणिकं किमपि नास्ति, पारमार्थ्यप्रमाणं नास्ति। भवत्समीपेपि परमार्थरूपेण ब्रह्मैकत्वविज्ञानसाधनार्थं किमपि प्रमाणं परमार्थरूपेण नास्ति। यतोहि सोऽपि अपरमार्थः अपगच्छति, मिथ्याभूतः खलु। अतः अनभ्युपगमेन अभियुक्तैः वाद अनधिकारः एव प्रतिपादितः। अतः भवत्समीपेपि प्रमाणं नास्ति, एतस्य समीपेपि प्रमाणं नास्ति, साधनमेव नास्ति चेत् विना साधनं भवान् भवत्पक्षं कथं साधयति? अतः भवान् वादार्थमेव तत्त्वबुभुत्सु कथा या वर्तते, वादः, तत्त्वविषयकचर्चा, विचारः, विमर्शः, तत्कृते एव भवान् न अधिकारी। प्रमाणस्यैव अनभिमुखमात्, वेदस्यैव अनभिमुखमात्, वेदस्यैव मिथ्यारूपमित्येवं रूपेण उक्तत्वात्। यद् शास्त्रमपि मिथ्या, शास्त्रजन्यज्ञानमपि मिथ्या इत्येवं रूपेण उक्तत्वादिति। परमार्थतः नास्ति खलु, शास्त्रमपि अपरमार्थम्, अपरमार्थेन शास्त्रेण परमार्थस्य साधनं कथं भवितुमर्हति? अतः अभियुक्तैः वाद अनधिकारः एव प्रतिपादितः। वादे अनधिकारः एव, यथा शून्यवादी वादस्य कृते अनधिकारी कस्यापि प्रमाणस्य अनङ्गीकारात्, तथा भवानपि वादस्य कृते अनधिकारी शास्त्रस्यापि मिथ्यात्वकथनात्। परमार्थतः शास्त्रं न वर्तते इत्येवं रूपेण अङ्गीकारात् इत्यभिप्रायः। अधिकारो अनुपायत्वात् न वादे शून्यवादिनः। अधिकारः किमर्थमिति चेत् अनुपायत्वात्, उपायः एव नास्ति, साधनमेव नास्ति। उपायो नाम साधनम्। अनुपायत्वात् किं प्रमाणम् अवलम्ब्य त्वं शून्यवादं साधयति इति चेत् सर्वं शून्यं, प्रमाणमपि नास्ति, साधनमपि नास्ति। शून्येनैव साधनेन शून्यं साधयामि इत्येवं रूपेण वक्तुं न शक्यते। तद्वदेव भवति। स्वप्नादेव भ्रान्तिमूलात् वाक्यात् भ्रान्तेर्निवृत्तिः यथा तथैव भवति, उपहास्यतां गच्छति। अतः उपायमेव नास्ति, साधनमेव नास्ति, साधनस्यैव अभावात् भवान् वादस्य कृते एव अनधिकारी। यद्यपि अनुमानमेकमेव प्रमाणम् इत्येवं रूपेण त्वं वदति, परन्तु अनुमानमपि शून्यमेव खलु। यद्यपि वेदः प्रमाणम् इत्येवं रूपेण त्वमपि वदति, परन्तु वेदः मिथ्यामूलः खलु। सर्वं मिथ्या चेत् परमार्थतः शास्त्रमपि नास्ति। अपरमार्थेन शास्त्रेण परमार्थस्य ब्रह्मतत्त्वस्य एकस्य ऐक्यस्य एकस्य तस्य अद्वितीयस्य साधनं कथं कर्तुं शक्नोति? अतः अनुपायत्वात् वादे अनधिकारः तदेव स्पष्टयन्ति। अधिकारो अनुपायत्वात् न वादे, वादे अधिकारः अनुपायत्वात् न कस्य? शून्यवादिनः। तद्वत् त्वत्कृते अपि अनुपायत्वात् वादे अधिकारः नास्ति। अपि च प्रत्यक्षदृष्टस्य प्रपञ्चस्य मिथ्यात्वं केन प्रमाणेन बाध्यते? केन प्रमाणेन साध्यते इति वक्तव्यम्। प्रत्यक्षेण वयं पूर्णरूपेण प्रबलेन प्रमाणेन प्रपञ्चस्य अनुभवमेव वयं प्राप्नुवन्तः स्मः। तत्तादृशस्य प्रपञ्चस्य खादामः, भुञ्जामः, स्वपामः, शरीरं वर्धयामः, शरीरं क्षीणयामः, सुखदुःखादिकम् अनुभवामः। प्रत्यक्षेणैव दृश्यमानस्य अस्य प्रपञ्चस्य
मिथ्यात्वं केन प्रमाणेन साध्यते प्रत्यक्षस्य दोषमूलत्वेन अन्यथा सिद्धिसम्भवात् केन प्रमाणेन प्रत्यक्षमपि दोषमूलम् दोषमूलत्वात् मिथ्यारूपत्वात् शास्त्रमूलत्वात् दोषमूलत्वात् तेनापि तत् न साध्यते प्रत्यक्ष प्रपञ्चस्य मिथ्यात्वमपि त्वं वक्ति इत्यतः अस्माभिः श्रोतव्यं केन प्रमाणेन साध्यते चेत् प्रत्यक्षेण इति वक्तव्यं प्रत्यक्षस्य दोषमूलत्वात् प्रत्यक्षतु दोषमूलम् इन्द्रियं खलु इन्द्रियं दोषमूलम् इन्द्रियादिषु दोषादिकं सम्भवति अतः तेन न साधयितुं शक्नोति निर्दोषं शास्त्रम् अनन्यथा सिद्धं प्रत्यक्षस्य बाधकमिति चेत् न अत्र तु प्रत्यक्षे तु दोषो अस्ति इन्द्रियादिषु शास्त्रेषु दोषो नास्ति निर्दोषं शास्त्रं यत् अनन्यथा सिद्धं तत् तेनैव प्रत्यक्षस्य बाधकं प्रत्यक्षस्य शास्त्रेणैव शास्त्रमेव वक्ति पश्यतु शास्त्रेणैव प्रपञ्चस्य मिथ्यात्वं साधयामः यतोहि शास्त्रं वक्ति ब्रह्म एकमेव सत्यमिति अयमात्मा ब्रह्म इति तत्त्वमसि इति अहं ब्रह्मास्मि इति एतत् सर्वं तु किमपि नास्ति अहमेव ब्रह्म अयं ब्रह्म सर्वं ब्रह्म तर्हि प्रपञ्चः नास्ति इत्येव खलु अभिप्रायः तत् केन ज्ञायते शास्त्रात् ज्ञायते शास्त्रं तु अनन्यथा सिद्धं निर्दुष्टं केन दोषेण जातं प्रत्यक्षम् अनन्तभेदविषयम् इति वक्तव्यम् प्रत्यक्षेण भेदः आलोक्यते शास्त्रम् अभेदं वक्ति सत्यं खलु तो इदानीं प्रत्यक्षेण भेदो दृश्यते इति चेत् तदपि कथम् अनन्तभेदः त्वयि भेदः तस्मिन् भेदः एतस्मिन् भेदः मयि भेदः मच्छास्त्रे भेदः सर्वत्रापि भेददर्शनमेव खलु भवति केन दोषेण जातम् अत्यन्तभेदविषयं भवति प्रत्यक्षं तद्भेदविषयं शास्त्रं निराकरोति तत्त्वमसि इत्यादिना अभेदप्रतिपादनेन प्रत्यक्षे किमपि दोषोऽस्ति अतः भेदः इति खलु वक्तव्यं केन दोषः कः केन दोषेण इदं प्रत्यक्षम् अनन्तभेदविषयं जातं अनादिभेदवासनाख्यदोषजातं प्रत्यक्षं प्रत्यक्षे अनादिभेदवासना वर्तते जन्मजन्मान्तरादेव भेदवासना अतः प्रत्यक्षे भेदस्य दर्शनं भवति अहं सः एषः अहङ्कारः ममकारः सर्वोपि भवति शास्त्रज्ञानम् आगच्छति चेत् अहं ब्रह्मास्मि इत्याकारकवाक्यजन्यज्ञानं भवति चेत् एतत् भेददर्शनम् अपगच्छति अतः प्रत्यक्षे यत् यो दोषः अस्ति भेददोषः स च दोषः अनादिवासनया समागतम् अनादिवासनरूपदोषवासनारूपदोषजातं प्रत्यक्षमिति चेत् हम तर्हि अनेनैव दोषेण जातं शास्त्रमपि अनादि भेदवासना जो जातमेव स्यात् खलु यतोहि शास्त्रमपि अनादि एकदोषमूलत्वात् शास्त्रप्रत्यक्षयोः न बाध्यबाधकत्वसिद्धिः बाध्यबाधकभावसिद्धिः अनादिवासनामूलदोषः यथा प्रत्यक्षस्य वर्तते तथैव शास्त्रस्यापि अनादिभेदवासनादोषमूलत्वं वर्तते इति उभयमपि दोषमूले समानं तर्हि दोषमूलकेन प्रत्यक्षेण यथा प्रपञ्चभेदनिवृत्तिः न भवति तथा शास्त्रजन्यज्ञानेनापि अयमात्मा ब्रह्म तत्त्वमसि अहं ब्रह्मास्मि इत्याकारकशास्त्रजन्यज्ञानेनापि दोषमूलेन शास्त्रेण तज्जन्यज्ञानेन प्रपञ्चनिवृत्तिः न भवति अतः प्रपञ्चः बाध्यः शास्त्रं बाधकम् इति वक्तुं न शक्यते
प्रपञ्चः बाध्यः प्रत्यक्षं बाधकम् इति यथा वक्तुं न शक्यते तथा शास्त्रमपि बाधकं भवति भेदं निवर्तयति इति वक्तुं न शक्यते। आकाशवायुवादिभूत तदारब्ध शब्दस्पर्शादियुक्त मनुष्यत्वादि संस्थान संस्थित पदार्थग्राहि प्रत्यक्षं शास्त्रं तु प्रत्यक्षाद्यपरिच्छेद्य सर्वान्तरात्मत्वाद्यनंत विशेषण विशिष्ट ब्रह्म स्वरूप तदुपासनाद्याराधन प्रकार तत्प्राप्तिपूर्वक तत्प्रसादलब्ध्य फल विशेष तदनिष्ट कारण मूल निग्रह विशेष विषयम् इति शास्त्र प्रत्यक्षयोः न विरोधः। शास्त्रमन्यत् प्रत्यक्षमन्यत्। शास्त्रं यद्वर्तते प्रत्यक्षं यद्वर्तते तत् पांचभौतिक शरीरमस्ति खलु अतः वदन्ति आकाशवायुवादिभूतं पञ्चभूतानि भूतादारब्धम् इदं शरीरम् एतस्मिन् शरीरे शब्दस्पर्शादि एतादि एतादृशगुणसंस्पर्शः भवति। पंचभूतसम्बन्धेन शब्दस्पर्शादि यत् गुणसम्बन्धः भवति। स्पर्शादियुक्त मनुष्यः अयं पंचभूतसम्बन्धेन शब्दस्पर्शादिरूपगुणसम्बन्धः तादृशगुणसम्बन्धेन युक्तः अयं मनुष्यः देहः यत् मनुष्यत्वसंस्थानं तदेव देहः मनुष्यत्वस्य कृते इदं संस्थानं देहः इत्यर्थः स्थानम् इत्यर्थः। तत्र पदार्थानां ग्रहणार्थं विद्यमानम् इदम् इन्द्रियं किं तत् चक्षुरादिकं तस्मात् जायमानं विज्ञानं प्रत्यक्षं सत्यं खलु। शास्त्रे तु एतादृश इन्द्रियसम्बन्धोऽपि नास्ति पाञ्चभौतिकदेहसम्बन्धोऽपि नास्ति पञ्चभूतसम्बन्धोऽपि नास्ति पंचभूतानां गुणभूतशब्दस्पर्शादि गुणसम्बन्धोऽपि नास्ति। शास्त्रं तु प्रत्यक्षाद्यपरिच्छेद्य सर्वान्तरात्मत्वाद्यनंत विशेषण विशिष्ट ब्रह्मस्वरूप प्रत्यक्षादिना इदम् इत्थम् एतावत् इत्येवं रूपेण परिच्छिद्य अवगन्तुं न शक्यते। इदं परं ब्रह्म एतादृशम् इत्थम् एतावत् इति अतः प्रत्यक्षाद्यपरिच्छेद्यं तत् परं ब्रह्म आत्मतत्त्वं परमात्मतत्त्वं। तदपि कथम् इदं परं ब्रह्म सर्वेषामपि अन्तर्यामि अतः प्रत्यक्षादिना अवगन्तुं न शक्नोति। मम केवलम् अन्तर्यामि चेत् कदाचित् अहं मयि विद्यमानं माम् आत्मानं दृष्ट्वा मत्तः कदाचित् तं साक्षात्कर्तुं शक्नुयाम् एवं नास्ति। सर्वेषामपि अयम् अन्तरात्मा। अहमपि महत्प्रयत्नं करोमि चेदपि मदात्मना अहं मामेव साक्षात्कर्तुं शक्नोमि न तु परमात्मानम्। अतः स्पष्टयति प्रत्यक्षाद्यपरिच्छेद्य सर्वान्तरात्मत्वाद्यनन्तविशेषणविशिष्टम्। एतद्विशेषणादिकं कीदृशमिति चेत् अन्यत्र कुत्रापि न घटते केवलं परमपुरुषे एव घटते। वयं कदाचित् एकस्य द्वयोः वा आत्मरूपेण भवितुं शक्नुमः। गुरुः भवति शिष्याणाम् आत्मा भवति आचार्यः भवति दीक्षाचार्यः सः शिष्याणां सर्वेषाम् आत्मा भवति।
परन्तु परमात्मा एतस्य तस्य इत्येवं न, सर्वेषामपि अन्तरात्मा, तदपि नियमनकर्ता। अतः तादृश अघटितघटनासामर्थ्यं यद्वर्तते विशेषणादिकं कुत्रापि न घटते, तादृशविशेषणादिकं परमपुरुषे वर्तते। तादृशविशेषणविशिष्टम् एतत् परं ब्रह्म, तस्य उपासनं, तस्य आराधनं, तत्प्रकारादिकं सर्वमपि शास्त्रं वक्ति। एतत् तत्प्रकारादिकं तत्प्राप्तिपूर्वक तत्प्रसादलभ्यफलविशेष तदनिष्टकरण तदनिष्टकरणमूलनिग्रहविशेषविषयमपि तत् यदि परमपुरुषस्य प्रसादेन एतत् प्राप्नोति तत् करोति, यदि परमपुरुषस्य कृते अन्तरात्मतत्त्वस्य कृते अनिष्टं करोति तदाधारेण निग्रहमपि यशः प्राप्नोति, तत्कृते अपि तत् कारणं भवति। तत्तादृशं विषयादिकं निखिलमपि शास्त्रं निरूपयति। अतः प्रत्यक्षं केवलम् एतदिन्द्रियेण यत् उपलभ्यते तदेव विषयरूपेण अवगन्तुं शक्यं। शास्त्रं तु परमपुरुषप्रसादः, परमपुरुषकृपा, तत्प्राप्ति, तदुपासनं, तद्विषयम् एवं तदनिष्टकरण निग्रहविशेषविषयमपि तत् शास्त्रम्। अतः शास्त्रस्य कृते को विषयः, प्रत्यक्षस्य कृते को विषयः इत्येवं रूपेण वयम् आलोकयामः चेत् शास्त्रप्रत्यक्षयोः द्वयोः अपि अजगजान्तरभेदः वर्तते। अजगजयोः अन्तरा यो भेदो अस्ति तावान् भेदो वर्तते। अतः शास्त्रप्रत्यक्षयोः विरोधः न भवितुमर्हति, न विरोधः कथमपि। शास्त्रं प्रत्यक्षेण यत् अवगन्तुं न शक्यते, शास्त्रेणापि तदवगन्तुं न शक्यते इति वक्तुं न शक्यते। प्रत्यक्षं तु एतावत् परिमितविषयं भवति, शास्त्रं तु एवं नास्ति, अपरिमितं तत् तादृशमपि विषयं तत् अवगमयति। नाम मद्दृष्ट्या तु, अस्मत्पक्षदृष्ट्या तु तयोर्मध्ये तावान् भेदः अस्ति, तद्भवानपि अङ्गीकरोति, अङ्गीकृत्यापि तत् शास्त्रम् अपरमार्थभूतम् इति वदति खलु। अपरमार्थभूतं तत् प्रमाणम्, अपरमार्थभूतं तत् प्रमाणं तेन परमार्थस्य तस्य परमपुरुषस्य एकस्य विज्ञानं भवति इत्येतत् यद्भवति, ऐक्यज्ञानं भवति इत्येतद् वदति, तत् त्वत्पक्षे भवितुं नार्हति इति दृष्ट्या एतदुपपादयति। एतत् अनादिनिधन, अतः स्पष्टयन्ति, अनादिनिधन अविच्छिन्नपाठसम्प्रदायाद्यनेकगुणविशिष्टस्य शास्त्रस्य बलीयस्त्वं वदता। वयं तु शास्त्रस्य अत्यन्तं बलीयस्त्वं वदामः। तस्य कृते आदिरपि नास्ति, अन्तोपि नास्ति। अनादिनिधनं तत् अविच्छिन्नपाठसम्प्रदायेन विद्यमानम् अनेकगुणविशिष्टं तत् तादृशं शास्त्रं तत् प्रत्यक्षापेक्षयापि सर्वथा बलीयत् प्रमाणम्। प्रत्यक्षपारमार्थ्यम् अवश्यम् अभ्युपगन्तव्यम्। बलीयस्त्वं वदता त्वया प्रत्यक्षस्य पारमार्थ्यम् अवश्यम् अभ्युपगन्तव्यं। प्रत्यक्षेण यत् प्रमाणेन अवलोक्यते तस्य परमार्थत्वं वक्तव्यमेव। परमार्थतोपि तत् प्रमाणम् इति त्वयापि वक्तव्यमेव। अन्यथा प्रपञ्चः मिथ्या इति वक्तुं प्रत्यक्षं प्रमाणम् इति वदति चेत् प्रत्यक्षेण यद् परमार्थेनैव खलु तद् वक्तव्यं, तर्हि तद्वर्तते इत्येव खलु अङ्गीकर्तव्यम्। अतः इति अलमलेन श्रुतिशतविततिशतवेग पराहत कुदृष्टियुक्त कुदृष्टिदुष्ट
युक्तिजालतूलनिरसनेन भवतां तु केवलं युक्तिः युक्त्या एव यथा कथमपि प्रपञ्चस्य मिथ्यात्वं वक्तव्यम् अभ्युपगमनीयम् इत्येवं रूपेण उपपादयति। पश्यन्तु भवत्कृते प्रपञ्चः दृश्यते पुत्रपौत्रादयः दृश्यन्ते शतवर्षानन्तरं ते न सन्ति घटो दृश्यते दिनानन्तरं घटो नास्ति मृगादयः वर्तन्ते 20 वर्षानन्तरं ते न सन्ति यतः एषः सर्वोपि मिथ्या शाश्वतो नास्ति इत्येवं रूपेण युक्त्या उपपाद्य प्रपञ्चस्य मिथ्यात्वं भवन्तः साधयन्ति। तद्युक्त्यादिकं यद्वर्तते तत् कुदृष्टियुक्तियुक्तम् कुदृष्टियुक्तयुक्तयः तर्काः ते सदृष्टियुक्ततर्काः न सन्ति कुदृष्टियुक्ततर्काः। एवञ्च अस्तु एषः तर्कः वेदानुकूलो वा इति चेत् न अनन्तवेदराशिविततिः अस्ति तद्वेगेन एतत् पूर्णरूपेण पराहतमपि युक्त्यादिकम् अतः वेदविरुद्धयुक्त्यादिकं तु वयं कथमपि अङ्गीकर्तुं न शक्नुमः। अतः तज्जालनिरसनार्थम् एतावान् प्रयासः अलम् इतोप्यधिकं तस्य युक्तेः निरसनस्य आवश्यकता अपि नास्ति मूलरूपेण विद्यमानयुक्तेस्तु निरसनम् अभूदेव। प्रपञ्चमिथ्यात्वकथनेन प्रपञ्चान्तर्गतः वेदस्यापि मिथ्यात्वमायाति मिथ्यामूलेन वेदेनैव ऐक्यज्ञानम् आगच्छति इत्यादिरूपेण उपपादनं तु सर्वथा भवत्सिद्धान्तस्य कृते एव पूर्णरूपेण कुठारघातम् उपजनयति। अतः इतोप्यधिकरूपेण निरसनार्थं प्रयासः अलम् इत्युपरम्यते इति शाङ्करमतनिराकरणं। तदग्रे भास्करमतनिराकरणम्। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति इत्याकारकस्य मतस्य निराकरणम् अभूत्। तत्परोपाध्यालीढं विवशम् इत्यस्ति खलु तत्पक्षम् अग्रे वयम् आलोच्य तत्पक्षविद्यमानदोषादिकञ्च उपदर्शयन्ति तन्मतनिराकरणं च करिष्यति। द्वितीयपक्षे तु तत् अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः। ನೋಡಿ ಪಾರಾಯಣ ಮಾಡೋ ಟೈಮ್ ಇರ್ತದೆ। अपि च किञ्च निवर्तकज्ञानस्य ज्ञातुः तत्सामग्रीभूतशास्त्रस्य च ब्रह्मं व्यतिरिक्ततया यदि